नमस्कार मित्राणि, शुभसन्ध्या। कान्ट्राक्ट् हैस्कूल् विंशतिद्वाविंशतित्रयोविंशतिनिमित्तं ये खलु सिद्धतां कुर्वन्ति तेषां कृते एव सत्रमिदं महत्त्वपूर्णं भवति। सत्रे वयम् अद्य चर्चां कुर्मः CST निमित्तं यत् संस्कृत सिलेबस् अस्ति तस्मिन् विषये एव। यद्यपि परीक्षासूचना एतावत्पर्यन्तं नागता, यतोहि परीक्षा प्रायः मार्च् मासे त्रयोविंशतिवर्षस्य मार्च् मासे एव सम्भवति। तथापि इदानीमेव यदि वयम् एकवारम् अभ्यासं प्रारम्भं कुर्मः तर्हि बहु लाभदायकः भवति एव। अतः सत्रेऽस्मिन् वयं चर्चां कुर्मः सम्पूर्ण सिलेबस् किम् अस्ति, पुनश्च सिलेबस् अनुगुणं केषां पुस्तकानां पठनीयं, कान् पुस्तकान् वयं पठामः, कान् विषयान् वयं पठामः, एतेषु सर्वेषु विषयेषु अस्मिन् सत्रे वयं चर्चां कुर्मः एव। यदि पश्यामः अत्र सिलेबस् अस्माकं पूर्णरूपेण 100 अङ्कानां भविष्यति, यतोहि विगतवर्षे अपि 100 अङ्कानाम् आसीत्, ऐषमपि तथैव प्रायः 100 अङ्कानां भविष्यति इति निर्धारितः अस्ति एव। विगतदिने अपि वयं एकं स्वतन्त्रं वीडियों कृतवन्तः, किन्तु तत्र काचित् समस्या आसीत् नेट्वर्क् मध्ये, अतः तत्र ध्वनिः किञ्चित् सम्यक् न आसीत्, किन्तु अत्र अद्य ध्वनिः सम्यक् अस्ति इति चिन्तयामि। अस्तु, एकवारं सिलेबस् पश्यन्तु। सिलेबस् सम्पूर्णमेव 3 भागेषु विभक्ताः सन्ति। प्रारम्भिकसमये शिक्षामनोविज्ञानं 30 अङ्कानाम् अस्ति। द्वितीय शिक्षादानपद्धतिः 30 अङ्कानाम् अस्ति। अनन्तरं भाषाज्ञानं 40 अङ्कानाम् अस्ति। अतः आहत्य यदि पश्यामः चेत् तत्र 100 अङ्कानां काचित् एका सिलेबस् अस्ति एव। अतः वक्तुं पारयामः यत् सम्पूर्णं 100 अङ्कानां ये प्रश्नाः आगमिष्यन्ति, ये प्रश्नाः भविष्यन्ति, एतेषु सन्दर्भेषु भविष्यन्ति एव। आगच्छन्तु एकवारं सम्पूर्णं सिलेबस् पश्यामः। तावत् पूर्वं ततः पूर्वं यदि भवन्तः चेनल् मध्ये नूतनाः सन्ति तर्हि OSSTT संस्कृत निमित्तमपि इतः भवन्तः वीडियो प्राप्स्यन्ति। कान्ट्राक्ट् टीचर् निमित्तं संस्कृत पुनश्च GK रीजनिङ्ग् वीडियो प्राप्स्यन्ति। CTET निमित्तमपि पेपर् 1 पेपर् 2 अपि कक्षा भवति। पुनश्च सम्पूर्ण सिलेबस् NCERT पुनश्च BSc ओडिशा मध्ये संस्कृतविषयाः सन्ति, तस्य अपि वीडियो अत्र उपलभ्यते। संस्कृतसम्भाषणस्य अपि वीडियो उपलभ्यते। टेलिग्राम समये अपि प्रविशन्तु, इतः भवन्तः PDF आदिकं प्राप्स्यन्ति एव। संस्कृत मीडियम् इति टेलिग्राम समूहस्य नाम अस्ति। अत्र पश्यन्तु, क्लासिकल् टीचर् संस्कृत मध्ये मुख्यरूपेण 30 अङ्कानां भाषामनोविज्ञानसन्दर्भात्, शिक्षादानपद्धतितः एव 30 प्रश्नाः, भाषाज्ञानतः एव 30 प्रश्नाः एवं रूपेण विभाजिताः सन्ति। प्रारम्भिकसमये पश्यन्तु, भाषामनोविज्ञानसम्पर्के के विषयाः सन्ति। अत्र प्रारम्भिकसमये भाषामनोविज्ञानक्षेत्रे प्रथमं भवति अधिगम अर्जनः। अधिगम और अर्जन इत्युक्ते अधिगम इत्युक्ते किं, पुनश्च अर्जन किम्। अधिगम अर्जन एतयोः मध्ये कः प्रभेदः, एतदपि तत्र भवति एव। अतः कश्चन अयम् अत्यन्तं महत्त्वपूर्ण अंशं भवति। CTET मध्ये अपि तस्मात् सन्दर्भात् प्रश्नाः आगच्छन्ति, पुनश्च CST मध्ये अपि तस्मात् सन्दर्भात् प्रश्नाः आगच्छन्ति, विगतेषु वर्षेषु अपि आसीत्। अतः अत्यन्तं महत्त्वपूर्णं भागं भवति एव। अतः तदर्थं किं पुस्तकं पठनीयम् अग्रे वदामि। इदानीं केवलं सिलेबस् एव पश्यन्तु। अनन्तरम् अस्ति भाषा अध्यापनके सिद्धान्त। भाषा अध्यापनार्थं के सिद्धान्ताः सन्ति, कस्य सिद्धान्तः किम् अस्ति, तस्मिन् सन्दर्भे प्रश्नाः सन्ति एव। परवर्ती प्रश्न अस्ति, सुनने और बोलने की भूमिका, भाषा का कार्य तथा बालक इसे किस प्रकार एक उपकरण के रूप में प्रयोग करता है। इतोपि अत्र अस्ति सुनने और बोलने। सुनने इत्युक्ते श्रवणं, श्रवणकौशलं, पुनश्च बोलने इत्युक्ते अत्र भवति भाषणकौशलम्। एतयोः विकासः कथं भविष्यति छात्राणां, तेन छात्रस्य कः लाभः अस्ति, अयं कश्चन सन्दर्भः भवति। पुनश्च मौखिक लिखित रूप में विचारों के संप्रेषण के लिए किसी भाषा के अधिगम में व्याकरण की भूमिका, व्याकरणपाठनस्य किम् आवश्यकता अस्ति अथवा किमर्थं कुत्र आवश्यकता अस्ति इत्यादि सन्दर्भे प्रश्नाः सन्ति एव। एतत् सर्वं भवति भाषामनोविज्ञानसन्दर्भात् ये प्रश्नाः आगच्छन्ति। सम्पूर्णभाषामनोविज्ञानसन्दर्भात् 30 प्रश्नाः आगच्छति। द्वितीय अस्ति एक भिन्न कक्षा में भाषा पढ़ाने की चुनौतियाँ, भाषा की कठिनाइयाँ, त्रुटियाँ और विकार। इत्युक्ते समावेशी कक्षा एकं विषयं जानाति एव, समावेशी कक्षा इति। समावेशी कक्षा सन्दर्भे एव एकं विषयम् अत्र आगच्छति। अनन्तरमस्ति भाषाकौशलं। भाषाकौशलसम्पर्के अस्ति भाषा बोधगम्यता और प्रवीणता का मूल्यांकन,
इत्युक्ते प्रवीणतामूल्याङ्कनम् इत्युक्ते अत्र सन्दर्भः भवति मूल्याङ्कनसन्दर्भे परीक्षणमूल्याङ्कनसन्दर्भात् आगच्छति। छात्राणां कथं वयं मूल्याङ्कनं कुर्मः, परीक्षणं कुर्मः, तस्मिन् सन्दर्भात् एव भवति। पुनश्च अध्यापन अधिगम सामग्रियों की पाठ्यपुस्तक इत्युक्ते अ, अत्र वक्तुं शक्नुमः पाठ्य उपकरणानि सहायकसामग्री शिक्षणसहायकसामग्रीसम्पर्के अन्य कश्चन अंशः बहुभाषी संसाधन अन्ते अस्ति उपचारात्मक अध्यापन। एते केचन अंशाः सन्ति, 7-8 विभागाः सन्ति खलु भाषामनोविज्ञानसम्पर्के एव। अग्रे एकवारं पश्यामः इतोपि के विषयाः सन्ति। तत्तु प्रथमभागे वयं चर्चितवन्तः 30 अङ्कानां सिलेबस्। इदं द्वितीयभागे पश्यन्तु शिक्षादानपद्धतिः। शिक्षादानपद्धतिमध्ये पश्यन्तु अत्र प्रारम्भिकसमये आगच्छति 30 अङ्कानां यः भागः अस्ति तदपि 3 भागेषु विभक्तः। प्रथमभागे आगच्छति संस्कृतशिक्षणम् इति। संस्कृतशिक्षणसम्पर्के एव प्रारम्भिकसमये प्रथम अन्वितिमध्ये आगच्छति। संस्कृतशिक्षणस्य सामान्यम् उद्देश्यं महत्त्वं च इत्युक्ते संस्कृतशिक्षादानस्य किम् उद्देश्यमस्ति इत्युक्ते सामान्य उद्देश्यं किं भवेत्, पुनश्च तस्य महत्त्वं किम् अस्ति, एतद्द्वयम् अत्र प्रारम्भिकसमये आगच्छति। न्यूनातिन्यूनम् एतस्मात् प्रश्नद्वयं तु भवति एव। परवर्ती प्रश्नः अस्ति माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं। माध्यमिकस्तरे इत्युक्ते किम् अस्ति, पुनः तत्र संस्कृतस्य पाठनस्य किं महत्त्वम् अस्ति, किम् उद्देश्यम् अस्ति, एतस्मात् सन्दर्भात् अपि न्यूनातिन्यूनम् एकः प्रश्नः भवति एव। संस्कृतशिक्षायाः सुगमकौशलं यानि खलु अस्माकं 4 कौशलानि सन्ति इत्युक्ते श्रवणं, भाषणं, पठनं, लेखनम्। एतेषु 4 कौशलेषु सम्यक् रूपेण प्रश्नाः आगच्छन्ति। सुगमं कौशलं 4 कौशलानि सन्ति, कौशलसन्दर्भात् अपि प्रश्नाः भवन्ति। पुनश्च श्रवणं, वाचनं, पठनं, लेखनम् एतत् कथं कार्यं करोति, कस्य लाभः कुत्र अस्ति, श्रवणेन कः लाभः भवति, अधिकश्रवणेन कः लाभः अस्ति, अधिकपठनेन कः लाभः अस्ति, एतस्मात् सन्दर्भात् अपि न्यूनान्यूनम् उभयसन्दर्भात् अपि 5-7 प्रश्नाः एवम् आगच्छन्ति। आहत्य नाम एतस्मात् सन्दर्भात् 10 अङ्काः आगच्छति एव। अतः प्रारम्भिकसमये संस्कृतशिक्षणम् इति सन्दर्भात् 10 अङ्काः आगच्छन्ति। संस्कृतशिक्षणस्य सामान्यम् उद्देश्यं, माध्यमिकस्तरे संस्कृतशिक्षायाः महत्त्वं, संस्कृतशिक्षायाः सुगमं कौशलं यत्र भवन्तः श्रवणं, भाषणं, पठनं, लेखनम् इति 4 कौशलानि भवन्ति। द्वितीयविभागः अस्ति भाषाशिक्षा इति, इत्युक्ते भाषा कथं पाठयिष्यति। प्रारम्भिकसमये तु संस्कृतभाषायाः महत्त्वविषये चर्चां कृतवन्तः। अत्र संस्कृतभाषापाठने काश्चन पद्धतयः सन्ति, यथा व्याकरण अनुवादपद्धतिः, यस्य अन्य एकं नाम अस्ति भण्डारकरपद्धतिः। भण्डारकर व्याकरण अनुवादपद्धतिद्वारा पाठनेन कः लाभः भवति, का च हानिः भवति, एतस्मात् सन्दर्भात् प्रश्नाः भविष्यन्ति। पुनश्च प्रत्यक्षपद्धतिः इति अस्ति। प्रत्यक्षपद्धतिमध्ये कः लाभः अस्ति, का हानिः अस्ति इत्यादि विषये अपि प्रश्नः आगच्छति। परोक्षपद्धतिः इन्डैरेक्ट् मेथड्, यथा प्रत्यक्षपद्धतिः चलति अस्माकं गद्यशिक्षणे, तथैव परोक्षपद्धतिः, अन्वयपद्धतिः पद्यशिक्षादानक्षेत्रे प्रचलति। तत्रापि अन्वयमध्ये भागद्वयं भवति, दण्डान्वयपद्धतिः, खण्डान्वयपद्धतिः, तस्मात् सन्दर्भात् अपि प्रश्नाः भवन्ति एव। अनन्तरम् अस्ति आरोहपद्धतिः, अवरोहपद्धतिः। आरोहपद्धतिः आसीत् एव अस्माकं व्याकरणशिक्षादानक्षेत्रे ग्रामर् पाठनकाले, तथैव अवरोहपद्धतिः अपि नाम व्याकरणशिक्षादानसमये आगच्छति। अतः एतस्मात् सन्दर्भात् इत्युक्ते संस्कृतभाषाशिक्षणार्थं याः पद्धतयः सन्ति तासां पद्धतीनां सम्पर्के एव इतोपि 10 अङ्कानां प्रश्नाः एव भविष्यन्ति एव। अतः अयं भागः अपि कश्चन अत्यन्तं महत्त्वपूर्णं भवति। कदाचित् 10 स्थाने 15 इति अङ्कानां प्रश्नः आगच्छति, कदाचित् 5 प्रश्नाः अपि आगच्छन्ति। यतोहि यद् सिलाबस् भवति, सिलाबस् इत्यस्य अनुकरणं कदापि सर्वकारः न करोति, तत्र मध्ये मध्ये परिवर्तनम् आनयति। कदाचित् भाषामनोविज्ञानसम्पर्कात् एव अधिकप्रश्नः भवति, कदाचित् भाषाज्ञानसन्दर्भात् इत्युक्ते शब्दरूपधातुरूपतः अधिकप्रश्नाः भवन्ति। अतः प्रश्नमध्ये कोऽपि किं नाम निर्धारितं न भवति, कदाचित् अधिकं भवति, कदाचित् न्यूनमपि भवितुम् अर्हति। तृतीयं भागं पश्यन्तु। प्रारम्भिकसमये संस्कृतशिक्षणं, भाषाशिक्षा, तृतीयसोपाने भाषासाहित्यशिक्षण परीक्षणपद्धतिः, भाषासाहित्यशिक्षण अथवा परीक्षणपद्धतिः किम् अस्ति, तस्मात् सन्दर्भात् 10 प्रश्नाः आगच्छन्ति। साहित्य इत्युक्ते गद्य, पद्य, नाटकम् एते एव आगच्छन्ति। गद्यं, पद्यं, नाटकं। गद्यपाठनार्थं गद्यपाठयोजना कथं भवेत्, अथवा गद्यपाठयोजना कीदृशी भवेत्, पद्यपाठयोजना कीदृशी भवेत्,
गद्यपद्यपाठयोजनायोः मध्ये कः प्रभेदः? गद्यपाठदा शिक्षादानार्थम् अस्माकं यद् किं हर्वटीयपञ्चपद्धतिः भवति, तस्य पालनं कथं भवेत् इत्यादि सर्वं तत्रैव उल्लिखितं भवत्येव। इत्युक्ते संस्कृतभाषा साहित्य सीखने के आकलन की विधि, इत्युक्ते गद्यपाठनाय का विधि भवेत्, गद्यपद्य प्रशिक्षणं, परीक्षणयोजना, शिक्षण गद्यपद्ये कथं प्रशिक्षणं दास्यते अथवा प्रशिक्षणे इत्युक्ते योजना का भवेत् गद्यपद्यस्य, पुनश्च परीक्षकस्य योजना, साफल्यं, परीक्षणस्य अन्वान्तरं साधनानि, श्रवणं, भाषणं, पठनं, लेखनम्। इत्युक्ते अन्तिमं भागम् अस्ति अस्माकं मूल्याङ्कनसम्पर्के। गद्यपाठयोजना यदा कुर्मः अन्तिमं मूल्याङ्कनं भवति। मूल्याङ्कने छात्रस्य श्रवणकौशलं कियत् सुदृढमस्ति, भाषणकौशलं कियत् सुदृढमस्ति, पठनकौशलं कियत् सुदृढमस्ति इत्यादि सम्पर्के ये प्रश्नाः भवन्ति ते प्रश्नाः तस्मिन् भागे एव आगच्छन्ति एव। इत्युक्ते मूल्याङ्कनपरीक्षणसम्पर्के भाषासाहित्यशिक्षणपद्धतिसन्दर्भात् 10 प्रश्नाः न्यूनातिन्यूनमेव भवन्ति एव। कदाचित् अल्पबहुतम् अपि भवितुम् अर्हति, अत्र संशयः नास्ति एव। परवर्ती अस्ति, अर्थात् तृतीयभागः अस्ति सन्दर्भगतप्रश्नाः, इत्युक्ते पेसेज्। पेसेज् सन्दर्भात् कियत् प्रश्नाः भवन्ति इत्युक्ते 15 अङ्कानां भवति। कदाचित् 20 भवितुम् अर्हति, 15 इति निर्धारितम् इति नास्ति। कदाचित् 10 आगच्छति, कदाचित् 15 आगच्छति। प्रश्नः किमस्ति? संस्कृतभाषायाः मौलिकं ज्ञानं। संस्कृतभाषाविषये यत् सामान्यं ज्ञानम् अस्ति तस्मात् सन्दर्भात् एव प्रश्नाः भवन्ति एव। अतः सहायकपुस्तकसूची अस्माकं किं भवेत् तस्मिन् विषये अपि अग्रे अहं वदामि। अनुच्छेदनिमित्तमपि सहायकपुस्तकसूची का भवेत् तदपि अग्रे अहं सूचयामि। अदृष्ट्वा सन्दर्भगतप्रश्नाः इति अत्र पक्षः इति अभवत् एव भ्रमवशात्। अदृष्ट्वा क्षम्यताम्, अत्र अदृष्ट्वा सन्दर्भगतः प्रश्नाः पक्षः इति अभवत् भ्रमवशात्। इत्युक्ते अनसीन् पेसेज् एकम् अनुच्छेदं भवति, तस्मात् अनुच्छेदात् प्रश्नाः भविष्यन्ति। व्याकरणसन्दर्भीयप्रश्नाः भविष्यन्ति, अनुच्छेदात् अपि प्रश्नाः भविष्यन्ति, कारकसम्बन्धीयप्रश्नाः भविष्यन्ति, विभक्तिसम्बन्धीयप्रश्नाः भविष्यन्ति, कृदन्ततद्धितसम्बन्धीयप्रश्नाः भविष्यन्ति। अतः भिन्नभिन्नरूपेण प्रश्नाः भवितुम् अर्हन्ति एव। परवर्ती समये अस्ति गद्यभागस्य एकः सन्दर्भः। अनसीन् पेसेज् मध्ये गद्यभागस्य एकः अनुच्छेदः भवितुम् अर्हति। इत्युक्ते कुतः आगमिष्यति? पञ्चतन्त्रता भवतु, हितोपदेशतः भवतु, एतस्मात् एतद् पुस्तकद्वयतः एव अधिकाधिकप्रश्नाः एव आगमिष्यन्ति। इत्युक्ते गद्यविभागस्य एव एते प्रश्नाः भवन्ति एव। परवर्ती समये अस्ति पद्यसन्दर्भात्। पद्यसन्दर्भात् के भविष्यन्ति? पूर्वमेघ अथवा उत्तरमेघ, अभिज्ञानशाकुन्तलम् अथवा एवं रघुवंशम्, एतस्मात् एतेषु नाम पुस्तकेषु कदाचित् प्रश्नाः भवितुम् अर्हन्ति एव। अतः वक्तुं शक्नुमः वयम् एते विषयाः अस्मिन् सन्दर्भे सन्ति इति। पुनश्च तस्मात् अपि पद्यविभागे अपि मुख्यरूपेण समासतः प्रश्नाः भवितुम् अर्हन्ति, प्रकृतिप्रत्ययतः प्रश्नाः भवितुम् अर्हन्ति, अथवा तस्मात् अपि विपरीतशब्दः अथवा प्रतिशब्दः इत्यादि भवितुम् अर्हति एव। इत्युक्ते भाषासम्पर्के एव अधिकाधिकत्र ध्यानं ददाति एव। परवर्ती अस्ति लाङ्ग्वेज् ऐटम्, इत्युक्ते भाषागतविषयाः। अत्र मुख्यरूपेण शब्दरूप धातुरूपसन्दर्भात् प्रश्नाः आगच्छन्ति। विगतवर्षेषु तु 10 इति अत्र उल्लिखितवान्, किन्तु अधिकः एव एतस्मात् सन्दर्भात् प्रश्नाः आसन्। यथा शब्दरूपात् बालक अकारान्त पुल्लिङ्गशब्दः, अकारान्तशब्दः, अकारान्त नपुंसकलिङ्गशब्दाः, इकारान्तशब्दाः, दीर्घैकारान्तशब्दाः, उकारान्तशब्दाः, एकारान्तशब्दाः, एवं प्रकारे ऋकारान्त हलन्तशब्दाः एवं भवितुम् अर्हन्ति एव। अतः शब्दरूपः कश्चन अत्यन्तमहत्त्वपूर्णभागं भवति एव। तदुपरान्त विशेषणसर्वनाम, सर्वनामसन्दर्भात् अपि प्रश्नाः भवितुम् अर्हन्ति। यथा सर्व, तद्, यद्, किम्, एते, अस्मद्, युष्मद्, एतस्मात् अपि प्रश्नाः भवितुम् अर्हन्ति। तदुपरान्त संख्यावाचक 1, 2, 3, 4, 5, 6, एतस्मात् अपि प्रश्नाः भवितुम् अर्हन्ति एव। पूर्णवाचकः प्रथम, द्वितीय इत्यादि अपि भवितुम् अर्हति। तथैव कश्चन अन्य एकः भागः भवति उपसर्गसन्दर्भात्। कृदन्त, स्त्रीप्रत्यय एते अपि एतस्मात् अपि सन्दर्भात् अपि प्रश्नाः भवितुम् अर्हन्ति। अहं तु अत्र दर्श इति लिखितवान्, किन्तु व्याकरणसन्दर्भात् कदाचित्
विंशति अङ्कानामपि प्रश्नाः भवन्ति एव। परवर्ती समये अस्ति शब्दज्ञानं, व्याकरणगतः पारिभाषिकशब्दः, एते प्रश्नाः अपि कदाचित् भवितुम् अर्हन्ति। पुनश्च सन्धि, अणत्वविधि, सत्त्वविधि, एतेषु सन्दर्भेषु अपि प्रश्नाः कदाचित् भवितुम् अर्हन्ति एव। अतः यदि वयम् एतेषु सर्वेषु विषयेषु यदि वयं ध्यानं दद्मः व्याकरणसम्पर्के, तर्हि कदाचित् परीक्षायाम् उत्तमाः अङ्काः भवितुम् अर्हन्ति। अग्रे सम्प्रति पश्यामः, एते तु अस्माकं सिलेबस् आसीत्। सम्प्रति पश्यन्तु, इतोपि अस्ति किञ्चित् संस्कृतसाहित्य इतिहास सम्पर्के। ये खलु संस्कृतसाहित्यक्षेत्रे कवीनां लेखकानां योगदानमस्ति, तस्मात् सन्दर्भात् अपि 15 अङ्कानां प्रश्नः आगच्छति। यथा गद्य, कविता, नाटक इत्यादीनां रचयिता कः अस्ति, यथा अधिकाधिकः भासः, कालिदासः, भवभूति, दण्डी, बाणभट्टः, भर्तृहरिः, जयदेवः, त्रिविक्रमभट्टः, श्रीहर्षः, एतेषु कविषु अत्र येषां नाम उल्लिखितः अस्ति भासतः समारभ्य श्रीहर्षपर्यन्तम्। एतेषु कविषु एतेषां कवीनां रचनाः, एतेषां कवीनां कृतयः, तेषां कालः, तेषां रचितानां नाटकानां नायकनायिकानां सम्पर्के अथवा तेषां नाटकसम्पर्के लघु लघु वाक्यमपि कदाचित् प्रसिद्धवाक्यमपि कदाचित् भवितुम् अर्हति। अतः संस्कृतसाहित्य इतिहाससन्दर्भात् अपि 15 अङ्कानां प्रश्नः अत्र भवति एव। साम्प्रतिकसमये पश्यन्तु, केषां पुस्तकसूची अस्माकं समीपे भवेत् एव। एतत् सहायकग्रन्थसूची इति अत्र वदति। प्रारम्भिकसमये अनुच्छेदनिमित्तं संस्कृतवल्लरी, संस्कृतसाहित्यमञ्जरी, यस्य प्रकाशनं सर्वकारपक्षतः भवति। BSc ओडिशा कटक्। सुलभरूपेण अपि उपलभ्यते, नाम आपणेषु। पुस्तकस्य मुखपृष्ठं पश्यन्तु, संस्कृतवल्लरी। यदि एतस्य पुरातनं पुस्तकं यदि लभ्यते चेत् उत्तमम् अस्ति। तत्र बहवः विषयाः सन्ति। तदुपरान्त् अस्ति संस्कृतसाहित्यमञ्जरी। एतस्मात् अपि अनुच्छेदाः आगच्छन्ति, अतः एतत् पुस्तकमपि अत्यन्तं महत्त्वपूर्णं भवति। आपणेषु उपलभ्यते एव सुलभरूपेण। परवर्ती अस्ति संस्कृतव्याकरणप्रदीपः, संस्कृतव्याकरणप्रकाशः। 9वी-10वीकक्षायाः छात्राणां कृते एव अस्ति। एतस्मात् एव व्याकरणाः भवन्ति। एतदस्ति व्याकरणप्रदीपः, नवमश्रेणीछात्राणां कृते अस्ति। तथैव संस्कृतव्याकरणप्रकाशः 10मश्रेणीछात्राणां कृते अस्ति। व्याकरणप्रकाशात् भवन्तः वाच्यपरिवर्तनं, स्त्रीप्रत्ययः, कृदन्तः, तद्धितः, एते विषयाः प्राप्तुम् अर्हन्ति। तथैव संस्कृतव्याकरणप्रतिभा इति पुस्तकात् सन्धि, समास, सन्धि, कारक इत्यादि विषयाः भवन्तः प्राप्तुं शक्नुवन्ति एव। अग्रे पश्यन्तु, इतोपि व्याकरणदर्पणः इति पुस्तकमस्ति। एतदपि पुस्तकम् ओडिशा टेक्स्ट् बुक् ब्यूरो सर्वकारपक्षतः प्रकाशनं भवति। एतस्य पुस्तकस्य मूल्यमपि बहु स्वल्पं भवति, 60 रूप्यकाणि अस्ति। एतेषां पुस्तकानां PDF भवन्तः टेलिग्राम्तः प्राप्स्यन्ति, अतः अहं वदामि टेलिग्राम् मध्ये प्रविशन्तु इति। अतः व्याकरणदर्पणमपि बहु उपादेयपुस्तकम् अस्ति, आपणेषु उपलभ्यते एव। +2 छात्राणां कृते पाठनाय एव आवश्यकी भवति। परवर्ती अस्ति संस्कृतभाषाशिक्षण शिक्षादानपद्धति प्रकाशनम्, ओडिशा सर्वकार कटकम्। पश्यन्तु, एतत् पुस्तकस्य मुखपुटम् एतद् भवति। संस्कृतभाषाशिक्षणं शिक्षादानं DLED छात्राणां कृते एव अस्ति। प्रकाशनम् एव माध्यमिकशिक्षापरिषद् ओडिशा पक्षतः भवति। अत्यन्तं महत्त्वपूर्णं पुस्तकम् अस्ति। यदि एतावत्पर्यन्तं भवान् OSSTD क्लियर् न कृतवान् तर्हि एतत् पुस्तकं पठतु, निश्चयेन क्लियर् भविष्यति, तत्र संशयः एव नास्ति। अतः एतत् पुस्तकम् इदानीं मार्केट् मध्ये न उपलभ्यते, अतः एतस्य PDF एव उपलभ्यते। मम टेलिग्राम् मध्ये अस्ति, प्रविशन्तु, पुस्तकं स्वीकुर्वन्तु। तदुपरान्त् +2+3 मध्ये ये विषयाः सन्ति, ते विषयाः यदि भवन्तः पठन्ति तर्हि भवन्तः उत्तमरूपेण अङ्कान् प्राप्स्यन्ति। इतोपि संस्कृतशिक्षणसम्बन्धीय ये प्रश्नाः भवन्ति, अधिकाधिकसंस्कृतशिक्षणविधिः इति एकं पुस्तकमस्ति, यस्य प्रकाशनं भवति उत्तरप्रदेश पक्षतः, उत्तरप्रदेश संस्कृतसंस्थानं पक्षतः, उत्तरप्रदेश संस्कृतसंस्थानतः। अतः इदं पुस्तकमपि अत्यन्तं महत्त्वपूर्णं भवति। एतस्य PDF अपि अहं शीघ्रं टेलिग्राम् मध्ये प्रेषयामि। इतोपि अत्र अस्ति एकं मनोविज्ञाननिमित्तं NCERT पक्षतः प्रकाशितं भवति। एतस्य PDF अपि इदानीमपि उपलभ्यते टेलिग्राम् मध्ये। भाषामनोविज्ञानम् इति पुस्तकम् अस्ति। एतत् पुस्तकमपि भवन्तः PDF डौन्लोड् कर्तुम् अर्हन्ति। आपणेषु अपि उपलभ्यते एव। एतेषां पुस्तकानां यदि सङ्ग्रहं कृत्वा इदानीम् आरभ्य यदि भवन्तः
सिद्धताम् आरम्भं कुर्वन्ति तर्हि आगामि मार्च् मासे यदा परीक्षा भवति तदा निश्चयेन सफलतां प्राप्स्यन्ति। अस्तु, एतावदेव अद्यतन सत्रमासीत्। पुनः मिलामः आगामि सत्रे। तावत्पर्यन्तं विरमामि। जयतु भारतं, वन्दे संस्कृतं, वन्दे मातरं। धन्यवादः।